श्रीमदखिलमहीमण्डलमण्डनधरणिधरमण्डलाखण्डलस्य निखिलसुरासुरवन्दितवराहक्षेत्रविभूषणस्य शेषाचलगरुडाचलवृषभाचलनारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य नादमुखबोधनिधिवीधिगुणसाभरणसत्त्वनिधितत्त्वनिधिभक्तिगुणपूर्ण श्रीशैलपूर्णगुणवशं वद परमपुरुषकृपापूर विभ्रमदतुङ्गशृङ्गगणद्गगनगङ्गासमालिङ्गितस्य सीमातिगगुणरामानुजमुनिनामाङ्कितबहुभूमाश्रयसुरधामालयवनरामायतवनसीमापरिवृत विशङ्कटतटनिरन्तरविजृम्भितभक्तिरस निर्झरानन्तार्याहार्यप्रस्रवणधारापूरविभ्रमद सलिलभरभरितमहातटाकमण्डितस्य कलिकर्दममलमर्दनकलितोद्यमविलसद्यमनियमादिममुनिगणनिषेव्यमाण प्रत्यक्षीभवन्निजसलिलमज्जननमज्जननिखिलपापनाशनपापनाशनतीर्थाध्यासितस्य मुरारिसेवकजराधिपीडितनिरार्तिजीवननिराशभूसुरपरातिसुन्दर सुराङ्गनारतिकराङ्गसौष्ठवकुमारताकृति कुमारतारकसमापनोदयदनूनपातकमहापदामयविहापनोदित सकलभुवनविदितकुमारधाराभिधानतीर्थाधिष्ठितस्य धरणितलगतसकलहतकलिलशुभसलिलगतबहुलविविधमलहति चतुररुचिरतरविलोकनमात्रविदलितविविधमहापातकस्वामि पुष्करिणी समेतस्य बहुसङ्कटनरकावटपतदुत्कटकलिकङ्कटकलुषोद्भटजनपातकविनिपातकरुचिनाटक करहाटककलशाहृतकमलारतशुभमज्जनजलसज्जनभरित निजदुरितहतिनिरतजनसततनिरर्गलपेपीयमानसलिलसम्भृतविशङ्कटकटाहतीर्थविभूषितस्य एवमादिमभूरिमञ्जिमसर्वपातकगर्वहापकसिन्धुडम्बरहारिशम्बर विविधविपुलपुण्यतीर्थनिवहनिवासस्य श्रीमतो वेङ्कटाचलस्य शिखरशेखरमहाकल्पशाखी खर्वी भवदति गर्वी कृतगुरुमेर्वीशगिरिमुखोर्वीधरकुलदर्वी करदयितोर्वीधरशिखरोर्वी सतत सदुर्वी कृतिचरणघनगर्वचर्वण निपुणतनुकिरणमसृणितगिरिशिखरशेखरतरुविकरतिमिरः वाणीपतिशर्वाणी दयितेन्द्राणीश्वरमुखनाणी योरसवेणी निभशुभवाणी नुतमहिमाणी यस्तरकोणी भवदखिलभुवनभवनोदरः वैमानिकगुरुभूमाधिकगुणरामानुजकृत धामाकरकरधामारिदरललामाच्छकनकदामायितनिजरामालय नवकिसलयमयतोरणमालायितवनमालाधरः कालाम्बुदमालानिभनीलालकजालावृतबालाब्जसलीलामल फालाङ्कसमूलामृतधाराद्वयावधीरण धीरललिततरविशदतरघनघनसारमयोर्ध्वपुण्ड्ररेखाद्वयरुचिरः सुविकस्वरदलभास्वरकमलोदरगतमेदुरनवकेसरततिभासुर परिपिञ्जरकनकाम्बरकलितादरललितोदरतदालम्बजम्भरिपुमणिस्तम्भ गम्भीरिमदम्भस्तम्भसमुज्जृम्भमाणपीवरोरुयुगल तदालम्बपृथुलकदलीमुकुलमदहरणजङ्घालजङ्घायुगलः नव्यदलभव्यकलपीतमलशोणिमलसन्मृदुल सत्किसलयाश्रुजलकारिबलशोणतलपदकमलनिजाश्रयबलबन्दीकृत। शरदिन्दुमण्डली विभ्रमदादभ्रशुभ्रपुनर्भवाधिष्ठिताङ्गुलीगाढनिपीडितपद्मावनः। जानुतलापधिलम्बिविडम्बितवारणशुण्डादण्डविजृम्भितनीलमणिमयकल्पकशाखा विभ्रमदायि मृणाललतायतसमुज्ज्वलतरकनकवलयवेल्लितैकतरबाहुदण्डयुगलः। युगपदुदितकोटिखरकरहिमकरमण्डलजाज्वल्यमान सुदर्शन पाञ्चजन्यसमुत्तुङ्गितशृङ्गावरबाहुयुगलः। अभिनवशानसमुत्तेजितमहामहानीलखण्डमदखण्डननिपुण नवीनपरितप्तकार्तस्वरकवचित महनीय पृथुलसालग्रामपरम्परागुम्भितनाभिमण्डलपर्यन्त लम्बमानप्रालम्बदीप्तिसमालम्बितविशालवक्षस्थलः। गङ्गाधरतुङ्गाकृतिभङ्गावलिभङ्गावह सौधावलिबाधावह धारानिभहारावलि दूराहतगेहान्तरमोहावह महिममसृणितमहातिमिरः। पिङ्गाकृतिभृङ्गारुनिभाङ्गारदळाङ्गामलनिष्कासितदुष्कार्यघनिष्कावलि दीपप्रभनीपच्छवितापप्रदकनकमालिकापिशङ्गितसर्वाङ्गः। नवदलितदळवलितमृदुललितकमलततिमदविहति चतुरतर पृथुलतर सरसतर कनकसरमयरुचिकण्ठिका कमनीयकण्ठः। वाताशनाधिपतिशयनगमनपरिचरणरतिसमेताखिलफणधरततिमतिकर कनकमयनागाभरणपरिवीताखिलाङ्गावगमितशयन भूताहिराजजातातिशयः। रविकोटिपरिपाटीधरकोटि।